में फूल, अक्षत आदि लेकर प्रारंभ में भगवान गणेश जी का स्मरण करना चाहिए। मंत्र समुख कपलो गज कर्णक लंबोदरस भिक्टो विघ्नाशो विनायक धूर्मकेतु गणाध्यक्षो भालचंद्रो गजानन द्वादशतानि नमानि य पठेच्छृणु यादपि विद्यारम्भे विवाहे च प्रवेशे निगमे तथा संग्रामे संकटे च विघ्नस्तस्य जायते। श्रीमन्महागणाधिपतये नमः। श्री लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराय नमः। वाणी हिरण्यगर्भाभ्यां नमः। शचीपुरन्दराभ्यां नमः। मारुतिचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। पंचकुल देवताभ्यो नमः। ग्राम देवताभ्यो नमः। वास्तु देवताभ्यो नमः। स्थान देवताभ्यो नमः। एतत् कर्म प्रधान देवताभ्यो नमः। सर्वेभ्यो देव्योभ्यो नमः। सर्वेभ्यो ब्राह्मणोभ्यो नमः। शिव का ध्यान ध्याय नित्यम गिरिनिवं चारु चंद्रावतंसं रत्नकुलोजालांगं परशुभिर्वराभिति हस्तं प्रसन्नं पदासीनं समन्तात सुतममैर्गणैर्व्याकृतं वसानं विश्वबीजं विश्वबीजं निखिल भयहरं पंचवक्त्रं त्रिनेत्रं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। ओम शिवाय नमः। गणेश का ध्यान सर्वमस्थूल तनुं गजेन्द्र वदनं लंबोदर सुंदरम प्रयस्यन्देन मदगंध लुब्ध मधुपव्यालोलगण्डस्थलं दन्तागातविधारितारिरुधिरे सिन्दूरशोभाकरं वन्दे शैलसुतासुतं गणपति सिद्धिप्रदं कामदं ध्यानार्थे पुष्पाणि समर्पयामि। श्री गणेशाय नमः। सूर्य का ध्यान रक्ताम्बुजवासन शेष गुणैक सिंधुं भानुं समस्त जगतां दीपं भजामि पद्द्वयाभयवरान् दत्तं कराब्जैर्माणिक्य मौलि मरुणांग रुचि त्रिनेत्रं ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। ओम शिवाय श्री सूर्याय नमः। दुर्गा का ध्यान सिंहस्ता शशि शेखरा मरकत प्रखस्य चतुर्भुजय शंखं चक्रं धनुष सच दधति नेत्रैः शोभिता मुक्ता गंगदाह कंगन रंच कांची रन्नुप्रा दुर्गा दुर्गति हारिणी भवतु नो रत्नरोल सत्कुंडला ध्यानार्थे अक्षत पुष्पाणि समर्पयामि। ओम श्री दुर्गाय नमः। दुर्गा पूजा विधान आवाहन आगस्त्वं महादेवी स्थाने चात्र श्रावत यावत् पूजा करिष्यामि तावत् त्वं सन्निधौ भव। श्री दुर्गा देवी नमः। दुर्गा देवी माँ आवाहयामि। आवाहनार्थे पुष्पांजलि समर्पयामि। पुष्प जल समर्पित करें। अनेक आसन अनेक रत्न संयुक्त नाना मणिगणान्वितं इदं हेममयं दिव्यमासनं प्रतिगृह्णातां। श्री जगदम्बे दुर्गा देवी नमः। स्नानार्थे पुष्पाणि समर्पयामि। आसन के लिए फूल दे। पाद गंगादिसवर्तीर्थेभ्य आनीतं तोयमुत्तमं पदार्थं ते प्रदर्शयामि। ग्रहण परमेश्वरी श्री जगदम्बाई दुर्गा देवी नमः। पाद्योपादं समर्पयामि। जल चढ़ाए। अर्ध अर्घ्य गंध पुष्पाक्षर युक्त मर्द संपादितं मया ग्रहण त्वं महादेवी प्रसन्ना भव सर्वदा। श्री जगदम्बाई दुर्गा देवी नमः। हस्तो अर्ध समर्पयामि। चंदन पुष्प अक्षर से युक्त अर्घ दे। आचमनं कर्पूरेण सुगंधेन वासितं स्वादु शीतलं तोयमाचमनीयार्थं ग्रहण परमेश्वरी श्री दुर्गा देवी नमः। आचमनं समर्पयामि। कर्पूर से सुवासित जल चढ़ाए। स्नान मंदाकन्यास्तु द्वयध्वारि सर्वपापहरं शुभं तदिदं कल्पितं देवी स्नानार्थ परिहितं। श्री जगदम्बाई दुर्गा देवी नमः। स्नानार्थं जलं समर्पयामि। गंगा जल चढ़ाए। स्नानान्ते पुराणाचमन जल समर्पयामि। जाचमन के लिए जल। दूध स्नानं कामधेनु समर्पणं सर्वेषां जीवनं परम पावनं यज्ञ हेतु सर्पयामि। स्नानार्थमर्पितं श्री दुर्गा देवी नमः। दुग्ध स्नानं समर्पयामि। दूध से स्नान कराए। दधि स्नानं पयसस्तु समुद्भूतं मधुराम्बलं शशिप्रभं दध्यानीतं मया देवी स्नानार्थं प्रतिगृह्णातां। श्री जगदम्बाय दुर्गा देवी नमः। दधि स्नानं समर्पयामि। घृत स्नान नवनीत समुत्पन्नं सर्वसन्तोषकारकं घृतं तुभ्यं प्रदर्शयामि। स्नानार्थं प्रतिगृह्णातां। श्री जगदम्बाय दुर्गा देवी नमः। घृत स्नानं समर्पयामि। मधु स्नान पुष्परेणु समुत्पन्नं सुस्वादु मधुरं मधु तेज पुष्टि समायुक्तं स्नानार्थं प्रतिगृह्णात्। श्री दुर्गे नमः। मधु स्नानं समर्पयामि। शर्करा स्नान इक्षुसार समुद्भूतां शर्करा पुष्टिं दां शुभां मलापहारिकां दिव्यां स्नानार्थं प्रतिगृह्णातां। श्री जगदम्बाय दुर्गा देव्यै नमः। शर्करा स्नानं समर्पयामि। पंचामृत स्नान पयोदधि घृतं च मधु च शर्करान्वितं पंचामृतं मया नीतं स्नानार्थ प्रतिगृह्णातां। श्री जगदम्बाय दुर्गा देव्यै नमः। पंचामृत स्नानं समर्पयामि। गन्धोकस्नं मलयाचल सम्भूतं चन्दनारु नागरु मिश्रितं सलिलं देवदेवेशी शुद्ध स्नानाय ग्रहतां श्री जगदम्बा दुर्गा देवी नमः। शुद्ध गंधोक स्नानं समर्पयामि। मलय चंदन और अरु से मिश्रित जल चढ़ाए। शुद्धोक स्नान शुद्धम यत् सलिलं दिव्यं गंगाजल समं स्मृतं समर्पितं मया भक्त्या स्नानार्थं प्रतिगृह्णतां श्री जगदम्बा दुर्गा देव्यै नमः। शुद्धोक स्नानं समर्पयामि। शुद्ध जल चढ़ाए। आचमनं शुद्धोक स्नानास्य आत्मनीयं जलं समर्पयामि। वस्त्र पर्युगं मया दत्तं कंचुकेन समन्वितं परिदेहि कृपा कृत्वा मातर दुर्गति नाशिनी श्री जगदम्बा दुर्गा देव्यै नमः। वस्त्रोपवस्त्रं कंचुक्यं च समर्पयामि। वस्त्रांते आचमन्यम जलम समर्पयामि। आचमन के लिए जल। फिर सौभाग्य सूत्र। सौभाग्य सूत्रम वरदे सुवर्णमणि संयुक्तम कंठे भजनामि देवेशी सौभाग्यम देहि में सदा श्री जगदम्बा ये दुर्गा देव्यै नमः। सौभाग्य सूत्रम समर्पयामि। चंदन श्रीखंडम चंदन दिव्यम गंधाढ्यम सुमनोहरम विलेपनम शूलश्रेष्ठ चंदनम प्रतिगृह्णताम श्री जगदम्बा दुर्गा देवी नमः। चंदनम समर्पयामि। हरिद्राचूर्ण हरिद्रांजिते देवी सुख सौभाग्यदायिनी तस्मात् त्वं पूजयामि सुखम शांति प्रिय में श्री जगदम्बा दुर्गा देवी नमः। हरिद्राम समर्पयामि। कुकुम कुकुमम कामदम दिव्यम कामनी काम संभवम कुकुमेनार्चिता देवी कुकुमम प्रतिगृह्णताम श्री दुर्गा देवी नमः। कुकुमम समर्पयामि। सिंदूर सिंदूर भरुणाभासं जपा कुसुम सन्निभम अर्पितं ते मया भक्त्या प्रसीद परमेश्वरी श्री जगदम्बा दुर्गा देवी नमः। सिंदूरं समर्पयामि। काजल चक्षुर्भ्यां काजलं रभ्यं सुभगे शान्तिकारकं कर्पूर ज्योतिषमुत्पन्नं गृहान् परमेश्वरी श्री दुर्गा देवी नमः। काजलं समर्पयामि। दूर्वा तीर्णकान्तमणिप्राख्य हरिताभिः सुजातिभिः दुर्वाभिराभिर्भवती पूजयामि महेश्वरी श्री जगदम्बाय दुर्गा देव्यै नमः। दूर्वाकुरां समर्पयामि। बिल्पत्रतीर्थं त्रिगुणाकारं त्रिदलं त्रिनेत्रं च त्रिधायुतं त्रिजन्मपासन्नानं बिल्पत्रं शिवार्पणं श्री जगदम्बा दुर्गा देव्यै नमः। बिल्पत्रं समर्पयामि। आभूषण हार कंगन केयूर मेखला कुंडलादि रत्नादि कोपेतु भूषण प्रतिगृह्णतां श्री जगदम्बा दुर्गा देव्यै नमः। आभूषाणि समर्पयामि। पुष्पमाला माल्यादिनी सुगंधिनी माल्यत्यादिनी भक्तितः मया हितानि पुष्पाणि पूजार्थं प्रतिगृह्णतां श्री जगदम्बा दुर्गा देव्यै नमः। पुष्पमालां समर्पयामि। नाना परिमल द्रव्य अबीरं च गुलालं च हरिद्रादि समन्वितं नाना परिमल द्रव्यं गृहान् परमेश्वरी श्री दुर्गा देव्यै नमः। नाना परिमल द्रव्यानि समर्पयामि। अबीर गुलाल हल्दी का चूर्ण चढ़ाए। सौभाग्य पेट का हरिद्रा कुकुमं च सिंदूरादि समन्वितं सौभाग्य पेट का मेतां गृहान् परमेश्वरी श्री दुर्गा देव्यै नमः। सौभाग्य पेटकां समर्पयामि। धूप वनस्पति शोधभूतो गंधाढ्यो गंध उत्तम आर्घ्य सर्वदेवानां धूपो यम प्रतिगृह्णतां श्री दुर्गा देव्यै नमः। धूप आघ्रापयामि। धूप दिखाए। दीप साजं च प्रतीक संयुक्तं बहिना योजितं मया दीपं गृहान् देवेशी त्रैलोक्य तिमिरापहं श्री जगदम्बाय दुर्गा देव्यै नमः। दीपं दर्शयामि। नैवेद्य शर्करा खंड खादानि दधि क्षीर घृतानि च आहार्थं भक्षभोजनं नैवेद्यं प्रतिगृह्णतां श्री जगदम्बाय दुर्गा देव्यै नमः। नैवेद्यं समर्पयामि। नैवेद्य आचमन्य नैवेद्यान्ते ध्यानमाचमन्य जलमूत्रापोहसनं हस्त प्रक्षालनार्थं मुख प्रक्षालनार्थं च जलं समर्पयामि। जल ऋतुफल केला सेब कुछ भी। इदं फलं मया देव स्थापितं पुरतस्तव तेन मे सफला वापतिर्भवे जन्मनि जन्मनि श्री दुर्गा देव्यै नमः। ऋतुफलानि समर्पयामि। ताम्बूल पूगी फलं महदिव्यं नागबलि दलैर्युतम् एलां वंग संयुक्तं ताम्बूलं प्रतिगृह्णतां श्री दुर्गा देव्यै नमः। ताम्बूलं समर्पयामि। इलायची लौंग पूगी फल आदि पान दक्षिणायं सहिता यथाशक्ति समर्पिताम् अनंत फलदामेन गृहान् परमेश्वरी श्री दुर्गा देव्यै नमः। दक्षिणा समर्पयामि। फिर सप्तशती का पाठ करके अंत में आरती आरती कदली गर्भ संभूतम कर्पूरम तु प्रदीपितम आरतीकम कुर्वे भस्मा वरदा भव श्री जगदम्बा दुर्गा देव्यै नमः। कर्पूर आरती समर्पयामि। उसके बाद आरती जय अम्बे गौरी।